अथ श्रीमद्भागवत महापुराणं स्कंदं 3 अध्यायं 28 श्लोकास् 1 to 15। अथ अष्टाविंशोऽध्यायः। श्रीभगवानुवाच योगस्य लक्षणं वक्ष्ये सबीजस्य नृपात्मजे मनो येनैव विधिना प्रसन्नं याति सत्पथम् स्वधर्माचरणं शक्त्या विधर्माच्च निवर्तनं दैवालब्धेन सन्तोष आत्मविच्छरणार्चनं ग्राम्यधर्मनिवृत्तिश्च मोक्षधर्मरतिस्तथा मितमेध्यादनं शश्वत विविक्तक्षेमसेवनम् अहिंसा सत्यमस्तेयं यावदर्थपरिग्रहः ब्रह्मचर्यं तपश्शौचं स्वाध्यायः पुरुषार्चनं मौनं सदासनजयः स्थैर्यं प्राणजयः शनैः प्रत्याहारश्चेन्द्रियाणां विषयान् मनसा हृदि स्वधिष्ण्यानाम् एकदेशे मनसा प्राणधारणं वैकुण्ठलीलाभिध्यानं समाधानं तथात्मनः एतैरन्यैश्च पतिभिः मनोदुष्टमसत्पथं बुद्ध्या युञ्जीतशनकैः जितप्राणो ह्यतन्द्रितः शुचौ देशे प्रतिष्ठाप्य विजितासन आसनं तस्मिन् स्वस्ति समासीन ऋजुकाय समभ्यसेत् प्राणस्य शोधयेन्मार्गं पूरकुम्भकरेचकैः प्रतिकूलेन वा चित्तं यथा स्थिरम् अचञ्चलम् मनोचिरात् स्याद्विरजं जितश्वासस्य योगिनः वाय्वग्निभ्यां यथा लोहं ध्मातं त्यजति वैमलं प्राणायामैर्दहेद्दोषान् धारणाभिश्च किल्बिषान् प्रत्याहारेण संसर्गान् ध्यानेनानीश्वरान् गुणान् यदा मनस्वं विरजं योगेन सुसमाहितं काष्ठां भगवतो ध्यायेत् स्वनासाग्रावलोकनः प्रसन्नवदनाम्भोजं पद्मगर्भारुणेक्षणं नीलोत्पलदलश्यामं शङ्खचक्रगदाधरम् लसत्पङ्कजकिञ्जल्क पीतकौशेयवाससं श्रीवत्सवक्षसं भ्राजत् कौस्तुभामुक्तकन्धरं मत्तद्विरेफकलया परीतं वनमालया परार्घ्यहारवलया किरीटाङ्गदनूपुरम्। अथ श्रीमद्भागवत महापुराणं स्कंदं 3 अध्यायं 28 श्लोकास् 16 to 30। काञ्चीगुणोल्लसत्श्रोणिं हृदयाम्भोजविष्टरं दर्शनीयतमं शान्तं मनोनयनवर्धनम् अपीच्य दर्शनं शश्वत् सर्वलोकनमस्कृतं सन्तं वयसि कैशोरे भृत्यानुग्रहकातरं कीर्तन्यतीर्थयशसं पुण्यश्लोकयशस्करं ध्यायेद्देवं समग्राङ्गं यावन्नच्यवते मनः स्थितं व्रजन्तमासीनं शयानं वा गुहाशयं प्रेक्षणीये हितं ध्यायेत् शुद्धभावेन चेतसा तस्मिन् लब्धपदं चित्तं
सर्वावयवसंस्थितं विलक्ष्यैकत्र संयुज्यात् अङ्गे भगवतो मुनिः सञ्चिन्तयेद्भगवतश्चरणारविन्दं वज्राङ्कुशध्वजसरोरुहलाञ्छनाढ्यम् उत्तुङ्गरक्तविलसन्नखचक्रवाल ज्योत्स्नाभिराहतमहत् हृदयान्धकारम् यत् शौचनिस्पृतसरित्प्रवरोदकेन तीर्थेन मूर्ध्न्यधिकृतेन शिवः शिवोऽभूत् ध्यातुर्मनश्यमलशैलनिसृष्टवज्रं ध्यायेच्छिरं भगवतश्चरणारविन्दम् जानुद्वयं जलजलोचनया जनन्या लक्ष्म्याखिलस्य सुरवन्दितया विधातुः ऊर्वोर्निधाय करपल्लवरोचिषा यत् संलालितं हृदि विभोरभवस्य कुर्यात् ऊरू सुपर्णभुजयोरधिशोभमानौ वोजोनिधि अतसिका कुसुमावभासौ व्यालम्बिपीतवरवाससि वर्तमान काञ्चीकलापपरिरम्भिनितम्बबिम्बम् नाभिह्रदं भुवनकोशगुहोदरस्थं यत्रात्मयोनिधिषणाखिललोकपद्मं व्यूढं हरिन्मणिवृषस्तनयोरमुष्य ध्यायेद्वयं विशदहारमयूखगौरम् वक्षोधिवासं वृषभस्य महाविभूतेः पुंसां मनोनयननिर्वृतिमादधानं कण्ठं च कौस्तुभमणेरधिभूषणार्थं कुर्यान्मनस्यखिललोकनमस्कृतस्य बाहूंश्च मन्दरगिरेः परिवर्तनेन निर्निक्तबाहुवलयानधिलोकपालान् सञ्चिन्तयेद्दशशतारम् असह्यतेजः शङ्खं च तत्करसरोरुहराजहंसम् कौमोदकीं भगवतो दयितां स्मरेत दिग्धामरातिभटशोणितकर्दमेन मालां मधुव्रतवरूथगिरोपघुष्टां चैत्यस्य तत्त्वममलं मणिमस्य कण्ठे भृत्यानुकम्पितधियेह गृहीतमूर्तेः सञ्चिन्तयेद्भगवतो वदनारविन्दम् यद्विस्फुरन् मकरकुण्डलवल्गितेन विद्योतितामलकपोलमुदारनासम् यच्छ्रीनिकेतमणिभिः परिसेव्यमानं भूत्या स्वया कुटिलकुन्तलबृन्दजुष्टं मीनद्वयाश्रयमधिक्षिपदब्जनेत्रं ध्यायेन्मनोमयमतन्द्रित उल्लसद्भ्रू। శ్రీమద్భాగవత మహాపురాణం స్కందం 3 అధ్యాయం 28 శ్లోకాస్ 31-44. తస్యావలోకమధికం కృపయాతి ఘోరతాపత్రయోపశమనాయ నిసృష్టమక్ష్ణోః స్నిగ్ధస్మితానుగుణితం విపులప్రసాదం ధ్యాయేచ్చిరం వితతభావనయా గుహాయాం हासं हरेरवनताखिललोकतीव्र शोकाश्रुसागरविशोषणमत्युदारं सम्मोहनाय रचितं निजमाययास्य भ्रूमण्डलं मुनिकृते मकरध्वजस्य ध्यानायनं प्रहसितं बहुलाधरोष्ठ भासारुणायिततनुद्विजकुन्दपङ्क्ति ध्यायेत् स्वदेहकुहरे अवसितस्य विष्णोः
भक्त्यार्द्रयार्पितमना पृथक् दिदृक्षेत् एवं हरौ भगवति प्रतिलब्धभावो भक्त्यार्द्रवत् हृदय उत्पुलकः प्रमोदात् औत्कण्ठ्यबाष्पकलया मुहुरर्द्यमानः तच्छापि चित्तभडिशं शनकैर्वियुङ्क्ते मुक्ताश्रयं यर्हि निर्विषयं विरक्तं निर्वाणमृच्छति मनः सहसा यथार्चिः आत्मानमत्र पुरुषो व्यवधानमेकम् अन्वीक्षते प्रतिनिवृत्तगुणप्रवाहः सोऽप्येतया चरमया मनसो निवृत्त्या तस्मिन् महिम्न्यव्यवसितः सुखदुःखबाह्ये हेतुत्वमप्यसति कर्तरि दुःखयोर्यत् स्वात्मन्विधत्त उपलब्धपरात्मकाष्ठः देहञ्च तन्न चरमस्थितमुत्थितं वा सिद्धो विपश्यति यतोऽध्यगमत् स्वरूपं दैवादुपेतमथ दैववशादपेतं वासो यथा परिकृतं मदिरामदान्धः देहोऽपि दैववशगः खलु कर्म यावत् स्वारम्भकं प्रति समीक्षत एव सासुः तं सप्रपञ्चमधिरूढसमाधियोगः स्वाप्नं पुनर्न भजते प्रतिबुद्धवस्तुः यथा पुत्राच्च वित्ताच्च पृतं मर्त्यः प्रतीयते अप्यात्मत्वेनाभिमताः देहादेः पुरुषस्तथा यथोल्मुकाद्विस्फुलिङ्गाः धूमाद्वापि स्वसम्भवात् अप्यात्मत्वेनाभिमताः यथाग्निः पृथगुल्मुकात् भूतेन्द्रियान्तःकरणात् प्रधानाज्जीवसंज्ञितात् आत्मा तथा पृथग्द्रष्टा भगवान् ब्रह्मसंज्ञितः सर्वभूतेषु चात्मानं सर्वभूतानि चात्मनि ईक्षेतानन्यभावेन भूतेष्विव तदात्मताम् स्वयोनिषु यथा ज्योतिः एकं नाना प्रतीयते योनीनां गुणवैषम्यात् तथात्मा प्रकृतौ स्थितः तस्मादिमां स्वां प्रकृतिं दैवीं सदसदात्मिकां दुर्विभाव्यां पराभाव्य स्वरूपेणावतिष्ठते इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे 28 श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।